वागीश्वराय विद्महे हयग्रीवाय धीमहि तन्नो हंसः प्रचोदयात्। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। सदा सतकृताकृत्य सन्मित्रा ऋषियोजयन् प्राणानुद्रामयन् मूरीकृतप्रारब्धलोपनः लक्षैव शिक्षया पापशेषमपि निर्मृतम् क्रिस्तोनस्तोभूत सूक्ष्मै सूक्ष्मसुसृजन् निरङ्कुशकृतापूरो नित्यकल्याणकारकः मूर्धन्यनाद्यास्वः शरीरभूत भृत्वोक्त घवेन्द्र भूलगत्रः स्वपतोमृतवस्सोम पूरुषत्रूढत्तमः विनयोजयस्तप्रसन्दो दासागस्वास्वकाम्बुधे जीवोर्णैरासाख्यै भूत्वोमजविक्रमः अम्बोर्निधिरन्नात्मा भगवतदिशिवगमनः अजोमगार्गस्वाभाव्यो विधामित्रप्रमोदः आनन्दोनन्दोनन्दर पुत्रधर्मानुविक्रमः अगर्वीकृताचार्य विदज्ञो ज्ञानदेवनः तत्त्वं तत्त्वविधेयात्मा जन्ममर्त्यजनादिकं भूर्भुवस्तुतरस्तान् प्रपितामहं यज्ञो यज्ञमधिर्यज्ञा यज्ञान्यो यज्ञमाविनः यज्ञमरुद्यज्ञमरुद्यज्ञे यज्ञभुक्यज्ञदानः यज्ञादिरुद्यज्ञभुक्यमण्डमण्डादिदेवः आत्मयोनिस्व यन्दाको वैगानस्वमनादिनः देवगेन्द्रनक्षिर्थाक्षिरी निजविक्रमः कालनेमि यावेरसौरस्फोरजनेश्वरः लोकात्मानुलोकेन केवलं एदिनाग्रहे कामदेव कामवार कामे कान्तर्वामः अनित्यस्य उर्विट्टो भैरो नन्दोदनन्दयः ब्रह्मण्यो ब्रह्मगन्धर्म ब्रह्म ब्रह्मविवर्तनः ब्रह्मवद्धारणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाकर्मो महाकर्मा महादेवो महाघटकः महाचतुर्महादेवो